शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनचूडामणीकृतविधुर्बलजीकृतवास्ते भवो भगवति भव्याय लीलाताण्डवपण्डितः लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलाम्बुधो विधुमुपश्रीगौरवास्याम्बुजावत् ज्ञात्वा शेषमतं नितेन वचसा सिद्धान्तमुक्तावली गूढार्थान् स्तनुते यथामति महादेवः परेषां मुदे। तर्हि तदादिशब्दानां शक्तिविचारः प्रसङ्गवशात् जातं। तदुत्तरं पदं विभजते इति पदचातुर्विध्यं स्वीकृत्य उच्यते। न पदचातुर्विध्यं वा एवं शक्तं पदं तच्चतुर्विधं योगं रूढं यौगिकं रूढं योगरूढं यौगिकरूढं चेति। क्वचिद् यौगिकरूढमिति क्वचित् नाम किञ्चित् इति अर्थे एवम् अग्रेपि नाम किञ्चित् योगं भवति किञ्चित् रूढं क्वचित् नाम वस्तुतः कुत्रचित् इत्यस्मिन् अर्थे आगच्छति तथा नास्ति। किञ्चित् किञ्चित् पदं यौगिकं भवति किञ्चित् पदं रूढं भवति किञ्चित् पदं यौगिकरूढं भवति इत्येवं रूपेण एवम् अग्रेपि। तत्र रूढिशब्दस्य गोमण्डलादिपदम् इत्यस्ति। तत्र मण्डपादि इत्यपि पाठः श्रूयते। तत्र वदन्ति मण्डलादि इत्यत्र बहुपुस्तकेषु मण्डपादि इति पाठः सः प्रामादिकः इति। किमर्थमित्युक्तौ मण्डपशब्दस्य किञ्चित् यौगिकार्थः सम्भवति इत्यभिप्रायः इति। मंडम पिबति इति रक्षति पाति मंडम पाति रक्षति इति मंडपः इति किमपि तथा उच्यते इत्यादिकं। तत्र बहुविचारः तत्र रामरुद्र्यां कृतं। तत् प्रकृते तु सः ग्रन्थः प्रामादिकः अतः सः पाठः प्रामादिकः अतः मण्डलादिपदं मण्डलशब्दस्य तु तथा किमपि वक्तुं शक्यते इत्यभिप्रायः इति। अनन्तरम् अवयवशक्तिविशेषे समुदायशक्तिरस्ति तद्योगरूढं यथा पङ्कजादिपदम् इत्युक्तम्। तत्र मध्ये रूढिज्ञानस्य केवल यौगिकार्थ ज्ञान प्रतिबंधकत्वादिति प्राञ्चः इति उक्तम्। नाम तत्र रूढिज्ञानं योगज्ञानं यौगिकज्ञानं प्रतिबध्नाति। अतः पङ्कजशब्दस्य यद्यपि कुमुदे शक्तिः सम्भवति योग अवयवशक्त्या तत्र रूढिज्ञानप्रतिबन्धकवशात् केवलं पद्मे एव तस्य बोधः इति अभिप्रायः। प्रतिबन्धकत्वादिति न च रूढिज्ञानस्य यौगिकार्थबुद्धौ प्रतिबन्धकत्वे यदि रूढिज्ञानं यौगिकार्थज्ञाने प्रतिबन्धकं तर्हि पद्मस्यापि कथं बोधः? यतः पद्मेपि यौगिकज्ञानमस्ति। तर्हि यौगिकज्ञानं रूढिज्ञानेन प्रतिबध्नाति इत्यतः पद्मस्य वा कथं वा बोधो भवति इत्याशङ्का। प्रतिबन्धकत्वे पद्मेपि योगार्थस्य पङ्कजनिकर्तृत्वस्य बोधो न स्यात्। पंकजनिकर्तृत्वम् इति यः अर्थः पद्मे अस्ति तस्य बोधः न स्यात् इति चेत् तथा न पद्मत्वावच्छिन्न विशेष्यत्व अनिरूपित पंकजपदजन्य पंकजनिकर्तृत्वावच्छिन्न विषयताशालि बोधं प्रति रूढिज्ञानस्य प्रतिबन्धकत्वम्। नाम पद्मत्वावच्छिन्न विशेष्यत्व अनिरूपितं यत् पंकजनिकर्तृत्वनिष्ठं प्रकारत्वं तादृश प्रकारताशालि बोधं प्रति एव रूढिज्ञानं प्रतिबन्धकं भवति। तर्हि किं जायते? कुमुदत्वावच्छिन्न विशेष्यता निरूपित पंकजनिकर्तृत्वावच्छिन्न विशेष्यता प्रकारताशालि बोधे एव प्रतिबद्धत्वं भवति रूढिज्ञान निरूपितं प्रतिबद्धत्वं, न तु पद्मत्वावच्छिन्न विशेष्यता निरूपित पंकजनिकर्तृत्वावच्छिन्न प्रकारताशालि बोधे। अवगतं वा न? नाम कीदृशज्ञानं प्रतिबद्धं स्यात् इत्युक्तौ यत्र पद्मं विशेष्यतया न भाति परं पंकजनिकर्तृत्वं प्रकारतया भाति। तदुच्यते पद्मत्वावच्छिन्न विशेष्यत्व अनिरूपिता या पंकजनिकर्तृत्वनिष्ठा प्रकारता तादृश प्रकारताशालि बोधं प्रति रूढिज्ञानं प्रतिबन्धकं। तर्हि किं जातं? पद्मत्वावच्छिन्न विशेष्यता निरूपित पंकजनिकर्तृत्वनिष्ठ प्रकारताशालि बोधः प्रतिबद्धः न भवति। अतः रूढिज्ञानेन तस्य प्रतिबन्धाभावात् पद्मे पंकजनिकर्तृत्व विषयक बोधः उपपद्यते। अतः कार्यकारणभावः सम्भवति इति प्राञ्चः इति उक्तं। रूढिज्ञानस्य केवल
रूढिज्ञानस्य केवल यौगिकार्थज्ञान प्रतिबन्धकत्वात् इति प्राञ्चः किन्तु वस्तुतस्तु इत्यनेन समुदायशक्त्युपस्थित पद्मे अवयवार्थ पंकजनकर्तुः अन्वयो भवति सान्निध्यात् वस्तुतः अत्र प्रतिबन्धकत्वम् इत्यादिकं किमपि नास्ति किमर्थम् इति चेत् किं वक्तव्यं नाम रूढिज्ञानं यौगिक नाम कीदृशशाब्दबोधम् ईदृशशाब्दबोधं प्रतिबध्नाति केवल यौगिक जन्यशाब्दबोधं प्रतिबध्नाति इत्यादिकम् उच्यते खलु तत्र प्रतिबन्धकत्वं कथं वक्तव्यं विरोधिज्ञानविषयत्वेन वा प्रतिबन्धकत्वं वक्तव्यम् उत कारणता विघटकत्वेन वा प्रतिबन्धकत्वं वक्तव्यं द्वेधा वक्तव्यं यदि विरोधः विषयः न भवति तर्हि कारणविघटकत्वेन प्रतिबन्धकत्वं वक्तव्यम् प्रकृते तु उभयं नास्ति नाम इदानीं चन्द्रकान्तमण्यभावः चन्द्रकान्तमणिः प्रतिबन्धकः प्रतिबन्धकः इत्युच्यते तर्हि तत्र प्रतिबन्धक अभावः कारणं खलु तद्विघटकत्वेन तर्हि अत्र तदेव उच्यते प्रतिबन्धकत्वं क्षम्यतां कारणविघटकत्वेन न जनकज्ञानविघटकत्वेन जनकज्ञानविघटकत्वेन यथा इदानीं स्वीकरोतु व्यभिचारज्ञानस्य प्रतिबन्धकत्वम् उच्यते अनुमितिप्रतिबन्धकत्वम् उच्यते करणप्रतिबन्धकत्वं वा भवतु तस्य कथं प्रतिबन्धकत्वम् अनुमितिं प्रत्यपि तस्य परम्परया प्रतिबन्धकत्वम् उच्यते कथं जनकज्ञानविघटकत्वेन अनुमितिं प्रति जनकज्ञानं परामर्शः व्याप्तिज्ञानं वा तस्य विघटकत्वेन नाम तस्य उत्पत्तौ इदं प्रतिबन्धकं भवति विरोधिविषयकत्वात् इदं प्रतिबन्धकं भवति अतः परम्परया अनुमितिं प्रत्यपि इदं प्रतिबन्धकं भवति तथा वा प्रकृते वक्तव्यं प्रकृते रूढिज्ञानं तथा किमपि नास्ति विरोधिविषयकं न जनकज्ञानविघटकमपि न तर्हि कथमस्य प्रतिबन्धकत्वं रूढिज्ञानस्य अतः रूढिज्ञानस्य प्रतिबन्धकत्वम् इति सम्यक् नास्ति इति प्राञ्चः इत्यनेन सूचितम् अतः उच्यते प्रतिबन्धकत्वं जनकज्ञानविघटकत्वेनैव इति नियमभङ्गम् अस्वरसं प्राञ्चः इत्यनेन सूचितम् इति नियमः जनकज्ञानविघटः प्रतिबन्धकः विरोध्यविषयकज्ञानस्य जनकज्ञानविघटकत्वेन प्रतिबन्धकत्वम् इति नियमः नाम रामरुद्र्यां प्रतिबन्धकत्वम् इत्यस्य विरोध्यविषयकज्ञानस्य इत्यादिः इत्युक्तं नाम विरोध्यविषयकज्ञानस्य कथं प्रतिबन्धकत्वं जनकज्ञानविघटनद्वारा विघटकत्वेनैव प्रतिबन्धकत्वम् इति नियमस्य स्वरूपं किमर्थं विरोधविषयकत्वे साक्षात् प्रतिबन्धकत्वं सम्भवति अतः जनकज्ञानविघटकत्वेन तस्य प्रतिबन्धकत्वं वक्तव्यं यदि रूढिज्ञानस्य एवमेव प्रतिबन्धकत्वम् उच्यते तर्हि एतादृशनियमस्य भङ्गः स्यात् अतः प्राचीनमतरीत्या रूढिज्ञानं प्रतिबध्नाति इत्यतः तत्र कुमुदविशेषक पंकजनिकर्तृत्वविषयकबोधो न भवति इत्यादिकं न वक्तव्यं परं समुदायशक्तिः शक्त्युपस्थिते पद्मे एव अवयवशक्तिरप्यस्ति मुक्तवल्यं समुदायशक्ति उपस्थित पद्मे अवयवशक्ति अवयवार्थ पंकजनिकर्तुः अन्वयः तर्हि अत्र किमस्ति यः समुदायशक्ति विषयः तत्र अवयवशक्ति शक्यः यः पदार्थः अवयवशक्त्या अथवा अवयवशक्ति विषयीभूतः यः पदार्थः सः अन्वेति तस्य अन्वये बाधकं किमपि नास्ति समुदायशक्तिस्तु कुमुदे नास्ति केवलं पद्मे अस्ति इत्यतः एव तत्र कुमुदस्य बोधो भवति इति युज्यते इति प्रतिबन्धकत्वं जनकज्ञानविघटकत्वेनैवेति नियमभङ्गम् अस्वरसं सूचं प्राञ्चः इत्यनेन सूचयन् मणिकारमतमाह वस्तुतस्त्विति इदं मणिकारमतं तत्त्वचिन्तामणिकाराणां मतं कथं भवति सान्निध्यात् रूढ्यर्थस्य सन्निहित उपस्थितिकत्वात्
नाम रूढ्यर्थं किं भवति शीघ्रोपस्थितिकत्वं भवति रूढ्यर्थस्य शीघ्रो तर्हि सान्निध्यं नाम किं तत्र कालतः शीघ्रम् उपस्थापितं भवति रूढ्यर्थः इति कृत्वा व्यक्तिवचनानां सन्निहितविशेषपरत्वनियमात् इति भावः किं तस्य अर्थः कः व्यक्तिवचनानां किञ्चित् व्यक्तितात्पर्यकाणां सन्निहितविशेषपरत्वम् उपस्थितविशेषपरत्वम् इति किञ्चित् व्यक्तितात्पर्यकाणां शब्दानां सन्निहितविशेषपरत्वं नाम पंकज शब्दस्य किञ्चित् व्यक्तितात्पर्यकत्वम् अस्ति का सा व्यक्तिः भवेत् यत् शीघ्रं शब्दानां अथवा व्यक्तिविशेषे तात्पर्यविशिष्टानां शब्दानां सन्निहितविशेषपरत्वं यस्य यः विशेषः सन्निहितः भवति शीघ्रम् उपस्थितो भवति यः व्यक्तिविशेषः यतः पंकजनिकर्तृत्वम् इति इदानीं सामान्यं जातं तत्र विशेषः यः कः विशेषः तत्र विशेषः नाम किं पंकजनिकर्तृत्व कर्तॄणां विशेषः तत् कुमुदं भवति पद्मोपि भवति तर्हि सन्निहितं यद् भवति यत् शीघ्रम् उपस्थितं भवति यस्य सान्निध्यं भवति तद्वाचकत्वम् इति नियमः रूढिपदान इदानीं पंकजशब्दः अस्ति अयं शब्दः व्यक्तिवचनं वा न वा व्यक्तिविशेषतात्पर्यकं व्यक्ति विषय किञ्चित् व्यक्तितात्पर्यकं तत्पदम् कीदृशव्यक्तितात्पर्यकं नाम का सा व्यक्तिः इति चेत् सन्निहितविशेषपरत्वं तस्य यत् सन्निहितः विशेषः तत्परत्वं भवति यत्किञ्चित् व्यक्तिः तत्र किं तस्य बोधो यस्याः कश्चित् व्यक्तेः बोधः भवेत् का सा व्यक्तिः भवेत् यत् सन्निहितविशेषः यत् शीघ्रम् उपस्थितः यः विशेषः भवति तत्परत्वं तर्हि पंकजशब्दस्य किञ्चित् व्यक्तितात्पर्यम् अस्ति तर्हि का सा व्यक्तिः इति चेत् सन्निहितपरं सन्निहितविशेषः कः पद्मं तत्परत्वम् इति नियमः उपस्थितविशेषतात्पर्यत्वम् इत्यर्थः असतिबाधके तथा च पद्मे तात्पर्यसत्त्वेन तात्पर्यमस्ति पद्मे रूढ्यर्थयोगार्थयोः परस्पर अन्वयबोधजनक सामग्र्यन्तरसत्त्वेन च सामग्र्यन्तरसत्त्वेन किं तत् सामग्री इत्युक्तं वा सन्निहित विशेषत्व तदेव परस्पर अन्वयबोधजनक सामग्र्यन्तरसत्त्वेन च रूढ्यर्थे एव योगार्थान्वयः नाम तत्र बाधः किमपि नास्ति योग्यता अस्ति सामग्र्यन्तरं योग्यता सामग्र्यन्तरं योग्यता इत्यपि स्वीकर्तुं शक्यते खलु अर्थाबाधः तर्हि रूढ्यर्थे योगार्थस्य अन्वये न कोऽपि बाधः अस्ति अतः सामग्र्यन्तरसत्त्वेन रूढ्यर्थे एव योगार्थान्वयः न कुमुदादौ न रूढिज्ञानस्य यौगिकार्थबुद्धौ प्रतिबन्धकत्वं न कुमुदादौ इति न रूढिज्ञानस्य यौगिकार्थबुद्धौ प्रतिबन्धकत्वं तथा च रूढिज्ञानस्य यौगिकार्थबुद्धौ प्रतिबन्धकत्वम् इति किमपि नास्ति केवलं किं सन्निहितवचनानां वा व्यक्तिवचनानां विशेषतात्पर्यपरत्वम् इति नियमम् अनुसृत्य रूढ्यर्थे एव योगार्थस्य अन्वये बाधकाद्यभावात् तत्र रूढ्यर्थे योगार्थस्य अन्वयः भवति तेन बोधो भवति न तु तत्र प्रतिबन्धकवशात् कुमुदौ इति न कुमुदे तावत् रूढिर्नास्ति इत्यतः तत्र यौगिकार्थान्वयः इत्यादिकं किमपि वक्तुं न शक्यते इति परिवसितम् एवं रूढ्यर्थ योगार्थयोः परस्पर अन्वयबोध सामग्री स्थले एव न कुमुदादेः पंकजपदात् बोधः यत्र तु तयोः परस्पर अन्वयबोध सामग्री विरहः तत्र कुमुदादेर्बोधो भवत्येव तदेव उच्यते
अवगतं वा इदं परस्परम् अन्वयबोधसामग्री अस्ति नाम रूढ्यर्थयोगार्थयोः परस्पर अन्वयबोधकसामग्री यद्यस्ति तदा एव कुमुदस्य न बोधः यदा तु सादृशसामग्री नास्ति नाम विपरीततात्पर्यं वा कुमुदतात्पर्येण यत्र पङ्कजशब्दस्य प्रयोगो वा तादृशं भवति चेत् तत्र तु कुमुदादेरेव बोधो भवति यत्र तु तयोः परस्परम् अन्वयबोधसामग्री विरहः तत्र कुमुदादेर्बोधो भवत्येव परन्तु कुमुदत्वेन रूपेण कुमुदत्वविशिष्टपङ्कजनिकर्तृत्वेन वा लक्षणया बोधः न तु कुमुदत्वेन रूपेण बोधः पङ्कजनिकर्तृत्वेन रूपेण कुमुदस्य बोधो भवति किन्तु यदि कुमुदत्वेन रूपेण अपेक्षते पङ्कजनि किं कर्तृत्वविशिष्टकुमुदत्वेन वा तत्तु लक्षणया एव भवति न तु शक्त्या अवयवशक्त्या तु कदापि न भवति यतः कुमुदे कदापि रूढ्यर्थो नास्ति शुद्ध पङ्कजनिकर्तृत्वेन तु शक्त्यैव केवल पङ्कजनिकर्तृत्वेन रूपेण पङ्कजनिकर्तुः बोधस्य तत्तु शक्त्या एव भवति तत्र पङ्कजपदस्यैव यत्र तु रूढ्यर्थे कुत्र अस्ति यत्र तु रूढ्यर्थस्य बाधः प्रतिसन्धीयते तत्र लक्षणया कुमुदादेर्बोधः तदेव उच्यते प्रतिसन्धीयते इत्यनन्तरं कुमुदत्वेन बोधे च तात्पर्यमिति पूरणीयम् नाम केवलं न भवति यत्र तु किमपि नास्ति किमुच्यते यत्र तु रूढ्यर्थस्य बाधः प्रतिसन्धीयते नाम किं रूढ्यर्थस्य बाधः तत्र कुमुद पद्मस्य बोधो न भवितुमर्हति इति बाधः चेत् तत्र कुमुदादेर्बोधः भवति इति मूले उक्तं किन्तु केवलं कुमुदादेर्बोधः इति न सम्भवति तत्र कुमुदत्वेन रूपेण तात्पर्यं च अपेक्षते अन्यदपि अपेक्षते सामग्र्यन्तरमप्यपेक्षते अन्यथा तूष्णीमेवमेव कुमुदस्य कुमुदत्वेन रूपेण बोधो कुमुदादेर्बोधः न भवति कुमुदत्वेन बोधे तात्पर्यं च अपेक्षते अन्यथा पङ्कजनिकर्तृत्वेन एव पङ्कजनिकर्तुः बोधः स्यात् न तु कुमुदस्य बोधः यत्र तु कुमुदत्वेन रूपेण बोधेन तात्पर्यं पद्मत्वस्य च बाधः तत्र च अवयवशक्तिमात्रेण निर्वाहः इत्याहुः जातम् यत्र स्थलपद्मादौ अवयवार्थबाधः तत्र समुदायशक्त्या पद्मत्वेन रूपेण बोधः यदि तु स्थलपङ्कजं जातीयम् एव तदा लक्षणयैव पङ्कजनिकर्तृकुमुदत्वेन बोधो लक्षणया एव भवति कुमुदत्वेन नाम तत् किमुच्यते यदि तु स्थलपङ्कजं विजातीयमेव भिन्नमेव यदि स्थलपङ्कजं नाम मेट्टतामर इत्युच्यते किं पूर्वं पाठनावसरे तु मया उक्तं साफ्रान् कलर् मध्ये बहु बृहत् भवति पुष्पं तद् डेकोरेटिव् फ्लवर् वत् भवति आर्चिड् वत् भवति तत् स्थलपङ्कजं नाम तद् यदि विजातीयमेव इत्युच्यते तदा तु लक्षणया एव तस्य बोधः पङ्कजनिकर्तृकुमुदत्वेन लक्षणया एव बोधो भवति रूढ्यर्थयोगार्थयोः परस्परसामग्री विरहोपलक्षणम् एततो तेन रूढ्यर्थबाधप्रतिसन्धान असत्त्वेपि यत्र सामग्र्यन्तरविरहः तत्रापि लक्षणया कुमुदादेर्बोधो भवत्येव तदेव उच्यते अन्ततो गत्वा यत्र रूढ्यर्थस्य बाधः तात्पर्यञ्च अस्ति कुमुदत्वेन रूपेण तदा तु कुमुदादेर्बोधः भवत्येव लक्षणया भवति सामग्र्यन्तरविरहः तत्रापि लक्षणया एव कुमुदादेर्बोधः अवयवशक्तिमात्रेण यत्र तु अवयवशक्तिमात्रेण कुत्र अस्ति कुत्र यत्र तु कुमुदत्वेन रूपेण बोधः न तत्पर्यज्ञानं पद्मत्वस्य च बाधः तत्र च अवयवशक्तिमात्रेण निर्वाहः इति आगच्छति कुत्र अस्ति इदं मया तत्र न वस्तुतस्तु मात्रपदेन लक्षण अनादारः सूचितः निर्वाहः पङ्कजनिकर्तृत्वेन कुमुदशाब्दबोधनिर्वाहः इति पद्मत्वेन बोधः पद्मत्वेनैव बोधः लक्षणया एव रूढ्यर्थतावच्छेदक पद्मत्वजातेः तत्र अभावेन रूढ्या तद्बोधना असम्भवात् लक्षणया एव किमर्थं वक्तव्यम् इत्युक्तौ पद्मत्वजातेः तत्र अभावात् कुमुदे अभावात् तत्र लक्षणया एव कुमुदत्वेन रूपेण कुमुदस्य बोधो भवति इति उच्यते अनेन पङ्कजपदात् यदि पङ्कजपदात् पङ्कजनिकर्तृत्वेन रूपेण यद्यपि कुमुदस्य यदि तत्तु पङ्कजनिकर्तृत्वेन चेत् शक्ति एव भवति एकं यत्र तु बाधः
यत्र तु रूढ्यर्थस्य बाधः पद्मत्वेन किं कुमुदत्वेन रूपे कुमुदस्य बोधे तात्पर्यं च अस्ति तत्र तु कुमुदादेर्बोधः लक्षणया भवति लक्षणा इत्येव वक्तव्यं तत्र कदापि किं कुमुदस्य कुमुदत्वेन रूपेण लक्षणां विना बोधो न भवति पङ्कजपदात् यथा कथञ्चित् भवति पद्मस्य भवति खलु पद्मत्वेन रूपेण यतः इदानीं रूढ्यर्थयोगार्थयोः परस्परं विरह बाधविरहः अस्ति खलु अतः तत्र तु अन्वयसत्वे तु भवति इति त्रेधा रूढ्यर्थे यदि योगार्थस्य अन्वये तात्पर्यमस्ति बाधश्च नास्ति इत्यादिकमस्ति तर्हि पद्मत्वेन रूपेण पङ्कजपदात् पद्मस्य बोधो भवति यदि तत्र बाधः अस्ति कुमुदत्वेन तात्पर्यं च अस्ति कुमुदबोधे तात्पर्यं तदा तु लक्षणया अन्यथा शक्त्या केवलं पङ्कजनिकर्तृत्वेन रूपेण पङ्कजनिकर्तुः बोधः तत् पद्मं वा भवतु कुमुदं वा भवतु अन्यत्र किमपि अत्र किमपि न उक्तमस्ति तर्हि अत्रैव अनेन पदनिरूपणम् अभवत्।